श्रीगुरुभ्यो नमः। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दिनः स्कन्दः कुमारः सेनानी स्वामी शङ्करसम्भवः गाङ्गेयहस्तामरचूडश्च ब्रह्मचारी च सिकिध्वजः तारकारीरुमापुत्रः क्रौनचारिश्च सदाननः शब्दब्रह्मा समुद्रश्च सिद्धः सरस्वतो गुहः सन्तकुमारो भगवान् भोग मोक्षफलप्रदः सरोजन्मा गणाधीशः पूर्वजो मुक्तिमार्गकृत् सर्वागमा प्रणीता च वाञ्छितार्थः प्रदर्शनः 28 नामानि मध्यानीति यः पठेत् पुष्या श्रद्धः मुक्तो युक्तो वाचस्पति भवेत् महामन्त्रा मायानीति मम नामानुकीर्तनं महाप्रज्ञानं व्याप्नोति नात्र कार्यवाचरन् सरवण भव।